महच्च मे महच्च मे संविच्च मे ज्ञात्रञ्च मे सूच्च मे प्रसूच्च मे क्षीरञ्च मलयञ्च मर्तञ्च मे अमृतञ्च मे क्ष्मञ्च मे नामायिच्च मे जीवादिच्च मे दीर्घायित्वञ्च मे नमित्रञ्च मे भयञ्च मे सुगञ्च मे सेनञ्च मे सूचाच मे सुदिनञ्च मे वंशान्दिष्टान्दिष्टान्दिः इति शुद्धोदकस्नानं समर्पयामि इति क्षीरेण स्नानम् ॐ आप्यायस्वसमेतते विश्वदस्व क्षीरेण स्नानं समर्पयामि ॐ आप्यायस्वसमेतते विश्वदस्वमवश्यम् भवावाजिस्वदङ्गते इति क्षीरेण स्नानं समर्पयामि क्षीरेण स्नानं शुद्धोदकम् आचमनीयं समर्पयामि फलोदकस्नानं या फलनीर्या अपला विश्वायाश्च विष्णुनेः बृहस्पतिप्रसूदान् स्नानमोर्जन्तकं वदः फलोदकस्नानं समर्पयामि फलोदकस्नानं शुद्धोदकम् आचमनीयं समर्पयामि अहं जातवेदस्य स्नवमस्वमराति यतानिदः तिवेदः सनःपारशदीर्घान् विश्वान् नावेव सिन्धुन्दरिदादिग्नेः तामज्ञवरणां तपसा ज्वलन्तीं वैरोचनीं कर्मबले सुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरस्वितरसे नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वास्ति विरति दुर्गानि विश्वान् ओष्टमद्वे भूदान उर्वे भवतोकायतनयायशय्याः विश्वानिनो दुर्गः जातवेदस्मिन् धन्मनावान् दुरितादिवर्षे अग्ने अत्रिवन्मनसा ज्ञानो अस्माकं वाद्यवितातनूनाम् वृत्तान्नाजितगुं सहमानमुग्रमग्निगुं भुवेम परमा सदस्ताद सनःपारशति शुद्धानि विश्वाक्षामद्भेवो अतिदुरितादिग्निः प्रक्नोषि गमीत्यवध्वरेषु समाच्चवोत नव्यच्छुस्ति स्वाञ्च अग्नेतनुवन् विप्रयस्म अस्मद्भिञ्च सौभगमाय यस्वान् गोदृष्टोमैषादुषिक्तं दवेन्द्रविष्णा रमिसञ्चरेम नागस्य पुष्टमपि संवसानो वैष्णवीं लोक इयमादयन्तम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् तामावहजातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम् अश्वपूर्वामृतमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमहुत्पये श्रीर्मा देवी सुताम् सम्भोस्मृतां हिरण्यप्राकारम् आद्रां निरन्ते दुःखां तर्पयन्ते पत्ने स्थितां पद्मवर्णां स्वामिहोरुत्पयस्यं सन्धां प्रवासां यशुतां जनन्तीं श्रियं लोके दीर्घष्टामुदाराम् तां लक्ष्मीं शरणमहं प्रपदे हिरण्यवर्तनेः रुद्राग्निवच्चितिं यस्य आनन्दो अक्रोधस्वेदश्च विष्णुर्नमः नमश्चरतिरोरमतां सा न विश्वासस्तु ऊर्ण्यर्तावारे अतन्नये एव सूर्यः उत न प्रिया प्रियासु सप्तस्वादादुष्टान् सरस्वती स्तोम्या आधोद आदपशे पार्थिवान्यरुगो अन्तरिक्षम् सरस्वती निदस्वाद निसुदस्त सप्तदा आदपञ्चा जातवर्धयन्ति वाचे एवाजिहव्य अभूद प्रयामहिम्ना महिना आसुचेकीते धुम्नेऽपिरन्य अवसामपस्ताम रथैव बृहति विभुवने एकतो वृत्य आजुषा सरस्वती स्तौम्य अभूद सरस्वत्यपिना आने शिवस्य मापत्परे पैसमान आतक द्विषस्वनस्तज्ञादेश्य अक्षमात्मदक्षेत्रान्यरानानि गन्म वाग्देव्यै च विद्महे सरस्वत्यै च धीमहि तन्नो वाणी प्रचोदयात् भूम्नाद्योर्वर्णामन्तरिक्षमहित्वा उपस्थे देव्यजितेऽग्निमन्नादमन्नाध्यायादते आयङ्गो वृष्टिरक्रमेतसनन्मातर पुनः वितरं च वियं शुभः त्रिगुं श्रद्धां विराजते वाक्पदम् बोलो राजराजेश्वरी माता की।